जगद्व्यापार वर्ज्यम प्रकरणात् अथन्निहितत्वाच्च जगद्व्यापार वर्ज्याधिकरणम् इदम् अन्तिमम् अधिकरणम् अस्मिन् अधिकरणे मोक्षस्वरूपे विशेषः उच्यते। मोक्षस्वरूपम् किम् रूपम् इति पूर्वमेव उक्तम्। मोक्षस्वरूपम् तावत् ज्ञानसंकोचस्य नाशः। ज्ञानसंकोचनाशे सति स्वाभाविकस्य अपहतपापत्वादि विशिष्टस्य स्वरूपस्य आविर्भावः भवति इति पूर्वस्मिन् अधिकरणे एव निरूपितमस्ति। तत्र अव्यवहितपूर्वाधिकरणे तावत् मुक्तस्य शरीराणि सन्ति वा न वा इति विचारः कृतः। ततः पूर्वस्मिन् अधिकरणे सङ्कल्पादेव तच्छ्रुतेः इत्यधिकरणे सङ्कल्पादेव शरीरेन्द्रियादिकं सः स्रष्टुं समर्थः इत्युक्तम्। ततः पूर्वस्मिन् अधिकरणत्रये मुक्तस्य मुक्तिर्नाम कीदृशी इति उपपादितम्। अस्मिन् अन्तिमे अधिकरणे मुक्तस्य यद् ऐश्वर्यं वर्तते तद् ऐश्वर्यं निरवधिकं भवति इति तु शास्त्रेण ज्ञायते। निरवधिकं चेत् सर्वेश्वरत्वादिकमपि अस्य भवति वा इति विचारः क्रियते। परमपुरुष असाधारणम् यत् सर्वेश्वरत्वादिकं तदपि अस्य भवति वा इति विचारः क्रियते। तत्र पूर्वपक्षी वदति जगत्सृष्ट्यादि परमपुरुष असाधारणं सर्वेश्वरत्वमपि अस्य भवति इति। सिद्धान्ती वदति तद्रहितं केवल परमपुरुष अनुभवविषयम्। अयम् आशयः परमपुरुषः यावत् अनुभवति तावत् अनुभवति इत्यर्थः। केवल परमपुरुषानुभवविषयम् इत्यस्य कोऽर्थः परमपुरुषानुभवः यादृशः भवति तादृश अनुभवः अस्य भवति इत्यर्थः। केवल परमपुरुषानुभवम् इत्यस्य परमपुरुषः यावदनुभवति तावदयम् अनुभवति इत्यर्थः अत्र उक्तः वर्तते। तद्विषये विचार्यते। पुनः जगदीश्वरत्वमपि वर्तते इति पूर्वपक्षी वदति। कुतः निरञ्जनः परमं साम्य उपैति इति परमपुरुषेण परमसाम्यापत्तिः श्रूयते। अनन्तरं सत्यसङ्कल्पत्वमपि मुक्तस्य श्रुतमस्ति। अपहतपाप्मा वज्रोहि मृत्यु इति श्रुतौ अन्ते सत्यसङ्कल्पत्वम् उक्तमस्ति। परमसाम्यं सत्यसङ्कल्पत्वञ्च सर्वेश्वर असाधारणं यद् जगन्नियमनं तद्विना कथं सङ्गच्छते। परमेश्वर असाधारणं यत् जगन्नियमनं तत् अस्य यदि न भवति तत् मुक्तात्मनः यदि न भवति तर्हि परमसाम्यं कथं वक्तुं शक्यते। सत्यसङ्कल्पत्वं कथं वक्तुं शक्यते। अतः सत्यसङ्कल्पत्वस्य परमसाम्यस्य च उपपत्तये समस्तजगन्नियमनरूपमपि मुक्तस्य ऐश्वर्यम् अस्ति इति पूर्वपक्षी वदति। श्रुतिद्वयमस्ति किल। तत्र परमसाम्यम् इति श्रुतिः एव प्रमाणम्। परमसाम्यश्रुतिरेव प्रमाणम्। परन्तु सत्यसङ्कल्पत्वं पृथक् श्रुतमस्ति। सत्यसङ्कल्पत्वमेव ऐश्वर्य उपादकम्। सत्यकामः इति पदस्य नित्यविभूतिविशिष्टः इत्यर्थः। तेन पदेन इदं लभ्यते। सत्यकामः सत्यसङ्कल्पः इति अन्तिमं पदमस्ति किल अबोधपाप्मादिवाक्ये। तत्र सत्यसङ्कल्पत्वं
यदि किंचित नियत विषयकं भवति तर्हि साम्यं न भवति किल। सत्यसंकल्पत्वं परमसाम्यस्य उपादकम्। सत्यसंकल्पत्वं पृथक् श्रुतमिति कृत्वा संकल्पादेवास्य पितरः समुत्तिष्ठन्ति इति सत्यसंकल्प इति पदमपि अस्ति किल। यात्मा पदपाप्मा इत्यत्र सत्यसंकल्प इति पदमस्ति। सत्यसंकल्पत्वं तावत् यदि सर्वैश्वर्य विघातकं भवति तर्हि सत्यसंकल्पत्वं न भवति। कतिचन विषये एव अस्य संकल्पः यदि अप्रतिहतः भवति तर्हि निरुपाधिकसत्यसंकल्पत्वम् अस्य नास्ति। भगवतस्तु निरुपाधिकसत्यसंकल्पत्वम् अस्ति तर्हि उभयोः साम्यं कथं भवति। अतः परमसाम्यापत्तिश्रुतिः तद् उपवादकश्रुतिः सत्यसंकल्पत्वश्रुतिः। एवं प्राप्ते प्रचक्ष्महे जगद्व्यापारवर्ज्यम् इति। जगद्व्यापारः निखिल चेतनाचेतन स्वरूपस्थिति प्रवृत्ति भेद नियमनम्। भेदशब्दः विशेषपरः। निखिल चेतनाचेतन स्वरूपस्थिति प्रवृत्ति विशेष नियमनम्। तत्र निखिल चेतनाचेतना सन्ति तेषां स्वरूपविशेषाः, तेषां स्थितिविशेषाः, तेषां प्रवृत्तिविशेषाः, एतेषां नियमनं कः करोति? भगवान् करोति। तदेव जगद्व्यापारशब्देन स्वीक्रियते। सः जगद्व्यापारः जीवस्य नास्ति मुक्तस्यापि। तद्वर्ज्यं निरस्तनिखिलतिरोधानस्य निर्व्याजब्रह्मानुभवरूपं मुक्तस्य ऐश्वर्यम्। तर्हि निर्व्याजब्रह्मानुभवरूपं मुक्तस्य ऐश्वर्यम् इत्यस्ति। तर्हि केवल परमपुरुषानुभवविषयम् इति संशये कोटिः अस्ति किल, तस्याः पङ्क्तेः अर्थः एवं वर्तते। सर्वेश्वरत्वं मुक्ते तस्य अर्थः अयं वर्तते। मुक्तस्य ऐश्वर्यं केवल परमपुरुषानुभवविषयम् इत्यत्र परमपुरुष अनुभवमात्रे मुक्तस्य ऐश्वर्यं वर्तते। केवल परमपुरुष अनुभवविषयं किं मुक्तस्य ऐश्वर्यम्? तदेव अत्र उक्तमस्ति निर्व्याज ब्रह्मानुभवरूपं मुक्तस्य ऐश्वर्यम्। ऐश्वर्यं परमपुरुष अनुभवमात्रे। यथेच्छं परमपुरुषं तच्छरीरं तत्सृज्यवर्गं च अयम् अनुभवितुं शक्नोति इत्यर्थः। कुतः प्रकरणात् निखिलजगन्नियमनं हि परं ब्रह्मप्रकृति आम्नायते। प्रकरणशब्देन प्रस्तावः विवक्षितः। परं ब्रह्म प्रकृत्य जगन्नियमनम् उक्तमस्ति। यतो वा इमानि भूतानि जायन्ते, येन जातानि जीवन्ति, यत्प्रयन्ति अभिसंविशन्ति, तद्विजिज्ञासस्तु तद्ब्रह्म इति। यद्येतत् निखिलजगन्नियमनम् मुक्तानामपि साधारणं स्यात् तर्हि जगदीश्वरत्वरूपं ब्रह्मलक्षणं न सङ्गच्छते। जगदीश्वरत्वं ब्रह्मणो लक्षणम्। जगदीश्वरत्वं कुत्र उक्तम्? यतो वा इमानि भूतानि जायन्ते इत्यत्र जगदीश्वरत्वमपि अन्तर्गतम्। येन जातानि जीवन्ति, यत्प्रयन्ति अभिसंविशन्ति इत्यस्ति किल। प्रयन्ति इत्यनेन मोक्षः उच्यते। इमानि भूतानि जायन्ते, येन जातानि जीवन्ति इत्यत्र जगदीश्वरत्वम् उच्यते। भगवान् अन्तर्यामी भूत्वा जगत् रक्षति। ततश्च इदं जगदीश्वरत्वरूपं ब्रह्मलक्षणं न सङ्गच्छते। असाधारणस्य हि लक्षणत्वम्। यदि जगदीश्वरत्वं मुक्तस्य जीवस्यापि भवति तर्हि असाधारण्यं न भवति। तथा सदैव सौम्येन मग्रासीदेकमेवाद्वितीयं तदैक्षत बहुस्यां प्रजायेय इति
तत्तेजोसृजत ब्रह्मवायुमग्रहति तदेकं सन्नव्यभवत् तच्छ्रेयोरूपमत्यसृजत क्षत्रं यान्येतानि देवतक्षेत्राणि इन्द्रो वरुण सोमो रुद्रः पर्जन्यः यमो मृत्युरीशानः इति आत्मा वा इदमेक एव अग्रः आसीत् नान्यत् किञ्चनमशत् सैक्षत लोकान् सृजा इति सैमान् लोकान् सृजत एको हवि नारायण आसीन ब्रह्मा नेशानः नेमेद्या वा पृथिवी न नक्षत्राणि नापो नाग्नि न सोमः न सूर्यः स एकाकी नरमेत तस्य ध्यानान्तस्थस्य एका कन्या दश इन्द्रियाणि इति महोपनिषदि वर्तते। अत्र तु एका कन्या दशेन्द्रियाणि तस्य ध्यानान्तस्थस्य एका कन्या दशेन्द्रियाणि कन्या नाम दीप्तियुक्ता इत्यर्थः कन दीप्ति कांति गतिषु इति धातु कन्या शब्द व्युत्पत्ति कन्याया कानी न चाहिए सूत्रे कन्या शब्द पाणिनिना निपातितः इति कौमुद्यापि वर्तते। अत्र कन्या शब्दस्य कन्या मनः प्रकाशकत्वात् इति शब्द प्रकाश यः पृथिव्यां तिष्ठन् पृथिव्या अन्तरा इत्यारभ्य य आत्मनि तिष्ठन् इत्यादिषु च निखिल जगन्नेमनम् परमपुरुषं प्रकृत्यैव श्रूयते एवञ्च प्रकरणात् असन्निहितत्वाच्च इति परमपुरुषं प्रकृत्यैव जगन्नेमनम् श्रुतमस्ति अतः जगन्नेमनम् ईश्वरस्यैव न मुक्तस्यापि जीवस्य असन्निहितत्वाच्च न चैतेषु निखिल जगन्नेमन प्रसंगेषु मुक्तस्य सन्निधानमस्ति मुक्तस्य सन्निधानम् एतेषु स्थलेषु नास्त्येव येन जगद्व्यापारः तस्यापि स्यात् मुक्तस्य अत्र प्रसङ्ग एव नास्ति एतेषु वाक्येषु व्यतिरेकेणापि निर्दिशति तत्र ईश्वरस्यैव प्रसङ्गः वर्तते मुक्तस्य प्रसङ्गो नास्ति। प्रत्यक्षोपदेशात् नेति चेन्न आधिकारिकमण्डलस्थोक्ते तत्र वदति पूर्वपक्षी सस्वराड् भवति तस्य सर्वेषु लोकेषु कामचारो भवति इति भूमविद्यायाम् इमान् लोकान् कामान्नि कामरूप्येन सञ्चरन् इति तैत्तिरीय उपनिषदि वर्तते तैत्तिरीय आरण्यके पञ्चम प्रपाठक तैत्तिरीय आरण्यके पञ्चम प्रपाठके वर्तते इमान् लोकान् कामान्नि नाम कामरूपम् अन्नं यस्य कामरूपं यस्य इष्टरूपवान् इष्टान्नः भवति सः तस्य यदि इष्टम् अस्ति तद् तस्य भोग्यं वर्तते तस्य इष्टं यद्रूपमस्ति तद्रूपं सः स्वीकरोति इति वर्तते किल प्रत्यक्षेण श्रुत्या मुक्तस्य जगद्व्यापारः उपदिश्यते स यथेच्छं करोति इत्युक्तत्वात् जगद्व्यापारवर्ज्यं न इति वक्तुं जगद्व्यापारवर्ज्यम् इति वक्तुं न शक्यते इति पूर्वपक्षः तन्न प्रत्यक्षेण इत्यस्य श्रुत्या इत्यर्थः उपदेशः वर्तते जगद्व्यापारस्य श्रुतेः इत्यर्थः। समाधानं वदति आधिकारिकमण्डलस्थोक्तेः आधिकारिकमण्डलस्थ उक्तेः आधिकारिकाः अधिकारेषु नियुक्ताः हिरण्यगर्भादयः तेषां मण्डलानि तेषां लोकाः तत्स्थाः भोगाः मुक्तस्य अकर्मवश्यस्य भवन्ति इत्यर्थः। तत्र हिरण्यगर्भादयः ये भवन्ति आधिकारिकपुरुषः भूलोकोऽपि स्वीकर्तुं शक्यते नाम हिरण्यगर्भकर्तृकसृष्टिः विषयभूतलोकः वर्तते किल तत्र अयं यथेच्छं सञ्चरति इत्यर्थः। तत्स्थाः भोगाः मुक्तस्य अकर्मवश्यस्य भवन्ति इत्यर्थः तस्य सर्वेषु लोकेषु कामचारो भवति इत्यादिना उच्यते
अकर्म प्रतिहत ज्ञान व मुक्त विकार लोकान ब्रह्म विभूति भूतान अनुभूय यथा कामं तृप्यति इत्यर्थः। तत्र ब्रह्म विभूति भूताः लोकाः अयमपि ब्रह्म विभूति भूताः लोकाः एवमेव तत्र ऊर्ध्वं सप्तलोकाः सन्ति अधः सप्तलोकाः सन्ति इति वदन्ति किल। एतेषु सर्वेष्वपि लोकेषु ब्रह्म विभूति भूतेषु विभूतिर्भूतिः ऐश्वर्यं किल ब्रह्म विभूति भूतेषु लोकेषु यथा कामं अयं तृप्यति इत्यर्थः। अप्रतिगत ज्ञानः ज्ञानस्य संकोचः नास्ति। तदेवं विकारान्तर्वर्तिनः आधिकारिक मण्डलस्थान् सर्वान् भोगान् विकारान्तर्वर्तिनः इत्यस्ति। इदमेव स्वारस्यम्। विकारान्तर्वर्तिनः नाम प्राकृतान् सर्वान् लोकान् प्राकृतसर्वलोकेषु वर्तमानान् भोगान् ब्रह्म विभूतिभूतान् अनुभवति इति उच्यते। न जगद्व्यापारः नाम तत्र अयं न सृजति, तत्र यथेष्टम् अनुभवति यथेष्टम् अनुभवति। तत्र लोकेऽपि यथा वर्तते, राजा वर्तते, राजा राजशासनं करोति, सः शास्ति। राज्ञः तत्र माता वर्तते, राजमाता इत्युच्यते, तस्याः अधिकारः कोऽपि न भवति राजशासने। तस्याः वा तस्य पुत्र्याः वा अधिकारः कोऽपि न भवति, परन्तु अस्मिन् राज्ये यथेष्टं विहर्तुं शक्यते, यथेष्टं विहर्तुं शक्यते। तत्र अस्मिन् राज्ये अभीप्सितानि सर्वाण्यपि भोक्तुं तादृशाः जनाः शक्नुवन्ति, परन्तु नेमनादिकं नास्ति। राजमातृदृष्टान्तः उच्यते। तस्याः सविधे सर्वेपि सेवकाः आगत्य प्रणामादिकं कुर्वन्ति इति हेतोः तया आदेशः दातुं न शक्यते। आदेशः राज्ञैव दातुं शक्यते, कश्चित् युवराजः भवति तेन कर्तुं शक्यते, परन्तु तत्र गौरवितत्वं वर्तते चेदपि अधिकारः न भवति। तद्वत् अस्य यथेष्टं भोगानाम् अनुभवः वर्तते इत्येव अर्थः। प्राकृतक्षेत्रेषु तत्र कश्चित् प्रश्नः भवति, तर्हि नित्यीभूतौ नित्यीभूतौ अस्य किमपि कार्यं नास्ति वा इति चेत्, नित्यीभूतौ भगवदनुभवस्य अस्ति, तत्र लीलाविभूतौ अपि अस्य अनुभवः वर्तते इति विशेषः उच्यते। तावदेव। यदि संसारिवत् मुक्तोऽपि विकारान्तर्वर्तिना भोगान् भुङ्क्ते, तर्हि बद्धस्य मुक्तस्यापि अन्तवदेव भोग्यजातम् अल्पं च स्यात्। यदि संसारी इव मुक्तोऽपि विकारान्तर्वर्तिनः भोगान् भुङ्क्ते, तर्हि बद्धस्य भोगः यथा अन्तवान् भवति, तद्वत् मुक्तस्यापि भोगः नाशप्रतियोगी भवति, अन्तवान् भविष्यति इति चेत् तत्र उच्यते विकारावर्ति च तथा हि स्थितिमः। विकारे जन्मादिके न वर्तते इति विकारावर्ति। विकारावर्ति च जन्मादिके विकारे न वर्तते इति विकारावर्ति। नित्यम् अनुभवति इत्यर्थः। निर्धूतनिखिलविकारम् निखिलहेयप्रत्ययकल्याणैकतानम् निरतिशय आनन्दम् परम् ब्रह्म सविभूतिकम् सकल कल्याणगुणम् अनुभवति मुक्तः। इदं वाक्यं केवल परमपुरुष अनुभवविषयम् इति यत् संशयकोटौ उक्तं किल तस्य विवरणम्। निर्धूतनिखिलविकारम् कोऽपि विकारः नास्ति। निखिलप्रत्यये कल्याणैकतानम् निरतिशयानन्दम् परम् ब्रह्म सविभूतिकम् सकलकल्याणगुणगणम् अनुभवति इति बहुरी समासः। सकलाः गणशब्दः नास्ति। सकलाः कल्याणगुणाः यस्य तत् सकलकल्याणगुणम् ब्रह्म परम् ब्रह्म सैभूतिकम् अनुभवति।
तद्विभूत्यन्तर्गतत्वेन विकारवर्तिनां लोकानामपि मुक्तभोग्यत्वम्। तो मुक्तभोग्यत्वम् तद्वि भगवद्विभूत्यन्तर्गतत्वेन विकारावर्ति विकारावर्तिनां नाश उत्पत्त्यादि शून्यम् इत्यर्थः। विकारे जन्मादिके न वर्तते इति विकारावर्ति अयम् आशयः। विकारावर्ति जन्मादि शून्यमेव अनुभवति, जन्मादि शून्यमेव अनुभवति। अत्र कश्चित् प्रश्नः, तस्य भोगः तस्य भोग्यजातम् अल्पं स्यात् इत्युक्तं किल, भोग्यजातम् अल्पं स्यात् इति किल प्रश्नः। भोगः अल्पः स्यात्, भोग्यजातम् अल्पं स्यात् इति किल प्रश्नः। समाधानं वदति, भोग्यजातम् अल्पं न भवति, सः नित्यमेव अनुभवति, अन्तवद अनन्तमेव अनुभवति, नित्यं वस्तुमेव अनुभवति। तत्र प्रश्नः, भो लीलायुभूतवर्तमानं सर्वं पदार्थम् अनुभवति इति भवान् वदति, परन्तु नित्यं वस्तु अनुभवति इति कथम् इति चेत्, परमपुरुषविभूत्यन्तर्गतत्वेन अनुभवः यदि भवति तर्हि तेन रूपेण एतत् सर्वस्यापि नित्यत्वमेव, एतत् सर्वस्यापि नित्यत्वमेव। कथं नित्यत्वम्? एकस्य वस्तुना नित्यत्व अनित्यत्वञ्च कथं भवति इति चेत्, एते पदार्थाः नाशिनः एव, तथा परमपुरुष विभूत्यन्तर्गतत्वेन रूपेण अयं यदा अनुभवति तदानीम् एते पदार्थाः लीलाविभूत्यन्तर्गताः पदार्थाः तदा तदा भिन्नाः भवन्ति चेदपि ये केचित् पदार्थाः लभ्यन्ते किल लीलाविभूतेः नित्यत्वात्, ये केचित् पदार्थाः सर्वदा सन्ति एव, अतः कामचारादिकं भवति। तथा हि परस्मिन् ब्रह्मणि निर्विकारे अनवधिकादिशयानन्दे मुक्तस्य अनुभवितृत्वेन स्थितिम् आह श्रुतिः। यदा ह्येवेश एतस्मिन् अदृश्ये अनात्मे अनिरुक्ते अनिलयने अभयं प्रतिष्ठां विन्दते अथ सः अभयं गतो भवति। रसो वयसः रसगृह्येवायं लब्ध्वानन्दी भवति इत्यादिक। यदा ह्येव एतस्मिन् अदृश्ये अनात्मे, अनात्मे नाम अव्याप्येत्यर्थः, अनिरुक्ते नाम शब्द निर्वचन अयोग्ये, अनिलयने अनाधारे अभयम् अभयार्थम् प्रतिष्ठाम् निष्ठाम् विन्दते अथ सः अभयम् गतो भवति। रसो वयसः रसगृह्येवायम् लब्ध्वानन्दे भवति इत्यादिक। तद्विभूतिभूतम् जगत् तत्रैव वर्तते, तस्मिन् लोकाः श्रुताः सर्वे, तदु नात्येति कश्चन इति श्रुतेः। अतः सविभूतिकम् ब्रह्म अनुभवन् विकारान्तर्वर्तिनः आदित्य आधिकारिकमण्डलस्थानपि भोगान् भुङ्क्ते इति सर्वेषु लोकेषु कामचारः इत्यादिना उच्यते, न मुक्तस्य जगद्व्यापारः। अयम् आशयः, सूत्रार्थमहं पुनः वदामि, विकारावर्ति च जन्मादिके विकारे न वर्तते इति विकारावर्ति इति ब्रह्मविशेषणम्। नित्यं ब्रह्म अनुभवति इत्यर्थः, विकाररहितं ब्रह्म अनुभवति इत्यर्थः। तद्विभूत्यन्तर्गतत्वेन विकारवर्तिनां लोकानाम् अनुभवे सत्येऽपि तस्य नित्यानुभवः एव वर्तते। नित्यं विकारावर्ति ब्रह्म यतः अयम् अनुभवति अतः अस्य भोग्यजातं नित्यमेव भवति इत्यर्थः, क्षयः नास्ति। किं भोगे एव स्वातन्त्र्यम् इति भोगे स्वातन्त्र्यम् इति यथेष्टं तर्हि किमर्थं कामचारः लीलाविभूतमेव उक्तम्? लीलाविभूतापि कामचारः, लीलाविभूतिविषये प्रश्नः, कामान्ये कामरूपेण सञ्चरन् इति लीलाविभूतिविषये किल उक्तमस्ति, तर्हि तु जगद्व्यापारः तस्य अस्ति इति प्रश्नः। नायं जगद्व्यापारः, तत्र लीलाविभूतौ स यथेष्टं सञ्चरति इत्यर्थः। श्रीवैकुण्ठे तस्य यद्यदस्ति तद्विषये इदानीं प्रश्नः नास्ति,
अत्र प्रश्नः कृतः इति कृत्वा अत्र तु व्यापारकरणार्थं नागच्छति भोगार्थम् आगच्छति इत्यर्थः. सत्यसंकल्प श्रुते संकोच कर्तव्य सत्यसंकल्पत्व श्रुते संकोच दर्शयतश्च एवं प्रत्यक्षानुमाने इति. प्रत्येगात्मनः मुक्तस्य नियाम्यभूतस्य नियन्त्रभूत परमपुरुष असाधारणं जगद्व्यापारूपं नियमनं न संभवति इत्युक्तम्. निखिल जगन्नियमन रूपो व्यापारः परमपुरुष असाधारणम् इति दर्शयतः श्रुतिस्मृति भीषास्माद् वातपवते भीषोदेति सूर्य भीषास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चमः पञ्चम इति इति मरुमया अभिधिस्तवे उक्तं किल मरुत्तरणिपावक त्रिदशनाथ कालादयः सुकृत्यमधिकुर्वते त्वदपराधतो बिभ्यतः. अनन्तरं तत्रैव अन्यदपि अस्ति महद् किमपि वज्रम् उद्यतमिवेति यच्छ्रूयते. तत्र कठवल्यां वर्तते किल महद् वज्रम् उद्यतमिव इत्यस्ति अङ्गुष्ठमात्रप्रमितः इति अधिकरणे इदं श्रुतिवाक्यम् अत्र उक्तं महत् किमपि वज्रम् उद्यतम् इव इति यच्छ्रूयते. तत्र रङ्गनाथ इति अनन्तरं तत्र भगवति सम्बोधनं वर्तते. एतस्य वा अक्षरस्य प्रशासने गार्गी प्रशासनं प्रकृष्टं शासनम् अन्तर्यामित्वं गार्गी सूर्या चन्द्रवसो विधृतो तिष्ठतः इत्यादि. एष सर्वेश्वरः एष भूताधिपतिः एष भूतपालः एष सेतुर्विधरणः एषां लोकानाम् असंभेदाय. तत्र सुषुप्त्युत्क्रान्त्योर्भेदेन पत्यादिशब्देभ्यः इति सूत्रव्याख्याने एतेषां शब्दानां विवरणं कृतमस्ति. स्मृतिः अपि वर्तते मयाध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुना अनेन कौन्तेय जगद्धि परिवर्तते मया अध्यक्षेण इत्युक्तम्. विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत् अहम् इदं कृत्स्नम् इदं कृत्स्नम् जगत् एकांशेन विष्टभ्य स्थितः इति अन्वयः. तथा मुक्तस्य सत्यसङ्कल्पत्वादिपूर्वकस्यापि आनन्दस्य परमपुरुष एव हेतुरिति श्रुतिस्मृती दर्शयतः. मुक्तस्य सत्यसङ्कल्पत्वादिपूर्वकस्यापि आनन्दस्य सत्यसङ्कल्पत्वस्य सङ्कोचः मुक्तस्य सत्यसङ्कल्पत्वादिपूर्वकः यः आनन्दः सोऽपि आनन्दः परमपुरुषहेतुकः. एष ह्येवानन्दयाति मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्येतान् ब्रह्मभूयाय कल्पते. सगुणान् समतीत्य एनां ब्रह्मभूयाय कल्पते. ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य अव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्य एकान्तिकस्य च इति. इदमपि स्पष्टम् मां च यो व्यभिचारेण भक्तियोगेन सेवते इत्यत्र सगुणान् समतीत्य त्रैगुण्यं समतीत्य एतान् ब्रह्मभूयाय एतान् त्रिगुणान् समतीत्य ब्रह्मभूयाय कल्पते. ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य इत्यस्ति किल ब्रह्मणो हि तत्र ब्रह्मशब्देन जीवः उच्यते. तत्रापि प्रतिष्ठाहमेव. एवञ्च सर्वस्यापि मुक्तिदशायामपि अहमेव हेतुः इति भगवान् वदति. यद्यपि अपदपापत्वादि सत्यसङ्कल्पत्वपर्यन्तः गुणगणः प्रत्यगात्मनः स्वाभाविक एव आविर्भूतः तथापि तस्य तथाविधत्वमपि परमपुरुषायत्तम्. इयं पङ्क्तिः अत्यन्तं मुख्या. तत् स्वाभाविकं सत्यसङ्कल्पत्वपर्यन्तम् उक्तम् परन्तु स्वाभाविकमपि सत्यसङ्कल्पत्वम् परमपुरुषायत्तम् तस्य नित्यस्थितिश्च तदायत्ता. तस्य नित्यस्थितिः तस्य सत्यसङ्कल्पत्वपर्यन्तस्य नित्यं स्थितिः वर्तते किल तदपि परमपुरुषायत्ता. परमपुरुषस्य एतन्नित्यतायाः नित्येष्टत्वात् नित्यतया वर्तते इति न कश्चिद् विरोधः.
अयमाशयः परमपुरुषस्य एतं नित्यता सत्यसंकल्पत्वपर्यन्तस्य या नित्यता वर्तते सः नित्येष्टा नित्येष्टा इति कृत्वा नित्यतया वर्तते न कश्चिद् विरोधः इति परमपुरुषस्य एतन् नित्यतायाः नित्येष्टत्वात् नित्यतया इदं सत्यसंकल्पत्वपर्यन्तं वर्तते इति न कश्चित् विरोधः इति अत्र प्रश्नः इच्छानन्तरं यदि भवति तर्हि इच्छाधीनत्वं भवति भवता इच्छाधीनत्वम् उच्यते नित्यत्वमपि उच्यते कथम् इति चेत् नित्येष्टत्वात् इत्युक्तं भगवता इष्टत्वादिति नोक्तम् अनादौ काले नित्यपदार्थस्वरूपादीनां तत्तत्क्षणे स्थितिं प्रति सम्यक् अवगच्छन्तु तत्तत्क्षणे स्थितिं प्रति तत्तत्पूर्वक्षणावच्छिन्न ईश्वरेच्छायाः कारणत्वं स्वीक्रियते एवं प्रतिक्षणमेव इच्छासत्त्वात् सर्वोपपत्तिः इति इच्छायाः आकारः इदं नित्यं भवतु इति वा भवतु इच्छात एव तव विश्वपदार्थसत्ता इति पञ्चस्तवे वर्तते वा पराशरभट्टस्य सूक्तिर्वा इच्छात एव तव विश्वपदार्थसत्ता इति रहस्यसारे इदं वाक्यम् उपात्तमस्ति इच्छात एव तव विश्वपदार्थसत्ता इति அபியுக்தர்கள் சொன்னார்கள் அப்படின்னு இச்சாத ஏவ தவ விஷ்வ பதார்த்த சத்தா இது தத்ர கிமர்த்தம் இதம் அஸ்மாபிஹி ஞாதவ்யம் ஏவம் வியாக்யானே வர்த்ததே தத்ர தாத்புரிய சந்திரிகாயாம் வர்த்ததே கிள தஸ்ய அஸ்ய விரோதா வர்த்ததே கிள தத்ர தி இச்சா விசேஷா உச்சதே தத்தத் பூர்வக்ஷணே பகவதா இச்சா விசேஷா ஸ்வீக்ரியதே अनादिकाले पदार्थाः सन्ति तत्तत्पदार्थस्य तत्तत्क्षणस्थितिं प्रति तत्तत्पूर्वक्षणीय भगवदिच्छा कारणम् इति लिख्यते अत्र लिख्यते परन्तु तात्पर्यचन्द्रिकायां तु किम् उक्तमस्ति तत्र इच्छायां सत्याम् इच्छायाम् अभावे इच्छायां भावे नाशयोग्यत्वम् इति न निवर्तित्वाभावः विरहरूपेण इच्छा प्रयुक्तत्वं नाम इच्छाभाव प्रयुक्त अभाव प्रतियोगित्वा अर्हत्वम् इति तथा उक्तं वा तद् उभयोः विरोधः एव भाति किल तत्र तु इच्छास्वरूपं तु नोक्तं भगवता तादृश इच्छा विशेषा नोपादिता चेत् उभयोपि एकमेव उभयोपि एकमेव तत्रैव योजनं कर्तव्यम् एवमेव परमपुरुषभोगोपकरणस्य लीलोपकरणस्य च नित्यतया शास्त्रावगतस्य परमपुरुषस्य नित्येष्टत्वादेव तथा अवस्थानम् अस्तीति शास्त्रादवगम्यते आचार्यैः इदमेव उक्तं नित्यपदार्थङ्गल् भगवानुडय नित्येच्छासिद्धङ्गल् इति अतः मुक्तस्य सत्यसङ्कल्पत्वम् परमपुरुषसाम्यञ्च जगद्व्यापारवर्ज्यम् इति भोगमात्रसाम्यलिङ्गाच्च इति अनन्तरसूत्रम् ब्रह्म याथात्म्यानुभवरूप भोगमात्रेण मुक्तस्य ब्रह्मसाम्यप्रतिपादनाच्च लिङ्गात् एवं वर्तते भोगमात्रसाम्यप्रतिपादनलिङ्गम् वर्तते भोगमात्रेण मुक्तस्य ब्रह्मसाम्यम् तस्मिन् अर्थे लिङ्गं वर्तते भोगमात्रेण
साम्ये लिंगम वर्तते जगद्व्यापार वर्ज्यम एव भगवत जगद्व्यापार वर्ज्यमेव मुक्तस्य ऐश्वर्यम् इति ज्ञायते। किं तद्लिंगम् सुमुश्रुते सर्वान् कामान् सह ब्रह्मणा युपश्चिता इति। अत्र भोगमात्र साम्ये भोगमात्रेण ब्रह्म साम्ये इदं वाक्यं लिंगम् इत्युक्तं किल, परंतु साक्षात् भोगमात्रे साम्यम् इति अस्ति वा? सह अश्रुते सर्वान् कामान् ब्रह्मणा युपश्चिता सह जिगिल अस्ति, भोगमात्रेण तेन साम्यम् अनुभवति इति अस्ति वा अस्मिन् श्लोके? नास्ति किल। इति चेत् तत्र स एवंवित् सर्वेषां भूतानां आत्मा भवति, यथा एषा देवता एवं सः, यथा एतां देवतां सर्वाणि भूतानि अवन्ति एवमेव इमं एवमेव एवं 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 विदं सर्वाणि भूतानि अवन्ति तेनो एतस्ति देवतायै सायुज्यं सलोकतां जयति इत्यादि वाक्यान्यपि अभिप्रेतानि। अत्र वाक्ये श्रुतिवाक्ये भोगे एव साम्यम् इति भोगे एव साम्यम् इति न स्पष्टं निर्दिष्टम्। सर्वान् कामान् इत्यनेन सर्वत्वम् उच्यते, सर्वविषयक अनुभवः अस्ति चेत् तेनैव लभ्यते। अस्ति भोः, मातृशब्दार्थः कुत्र अस्ति? मातृशब्दार्थः नास्ति किल, भोगसाम्यम् अस्ति तत्र उक्तमस्ति, अन्य अन्यदपि भवतु इति कश्चित् प्रश्नः भवति, साम्यमिति शब्दोऽपि नास्ति तत्र। अत्र वर्तते श्रुतप्रकाशिकाया उपात्तवाक्ये स एवंवित् सर्वेषां भूतानाम् आत्मा भवति यथा एषा देवता एवं सः, साम्यमुक्तम् यथा शब्देन, यथा एतां देवतां सर्वाणि भूतानि अवन्ति एवम् एवम् एवमेव एवं पंक्ति एवं हैवं विदम्। एवं हैवं विदम् एवं हैवं एवं हैवं विदम् सर्वाणि भूतानि अवन्ति तेनो एतस्ति देवतायै सायुज्यं सलोकतां जयति इति वर्तते। अत्र श्रुतप्रकाशिकायां स्पष्टम् उक्तम् छागो वा मन्त्रवर्णादिति न्यायात् सामान्येन अवगतम् साम्यम् भोगसाम्ये दृष्टे तादृशसाम्यविशेषे पर्यवस्यति इत्यर्थः। अत्र वाक्ये सामान्यतः तत्र साम्यम् ज्ञातम्, स एवं वित् सर्वेषां भूतानाम् आत्मा भवति इति वाक्ये साम्यम् ज्ञातम्, तच्च साम्यम् तत्र भोगसाम्यप्रतिपादकम् वाक्यम्, भोगसाम्यप्रतिपादकम् वाक्यम् तैत्तरीयकम् यदि श्रुतम् तर्हि तत्र पर्यवस्यति इत्यर्थः। सामान्यतः साम्यम् श्रुत्यन्त्रेण ज्ञातम्, तच्च साम्यम् भोगसाम्यप्रतिपादक वाक्यम् यदि श्रुतम् तर्हि तत्रैव पर्यवस्यति इति अभिप्रायः। भोगसाम्ये दृष्टे तादृशसाम्यविशेषे पर्यवस्यति इत्यर्थः। अत्र भावप्रकाशिकायाम् इतोपि किञ्चित् दूरं गतम्। यद्यपि उदाहृतवाक्यानां न ब्रह्मविद्विषयत्वम् तथापि तुल्यन्यायतया ब्रह्मविद्विषयेऽपि भोगसाम्ये लिङ्गतया पर्यवस्यति इति भावः इति लिखितम्। इदानीं तु अत्र भौतृसाहित्यमादयः उक्तं खलु, सः ब्रह्मणा विवश्चिता इति एवं
ब्रह्मसाम्य प्रतिप भोगमात्रेण ब्रह्मणा सह अयं सर्वान् कामान् अश्नुते इति कर्तृत्वसाम्ये स्वीक्रियमाणे एव सम्भवति अत्रैव अस्ति अत्रैव अस्ति अतैव अत्र ननु इति सम्भवति इति भावप्रकारम् दृष्टमस्ति तत्र इदमेव वाक्यं कुत्रापि अस्ति इति मया उक्तं किल अत्रैव अस्ति तत्र ननु सह ब्रह्मणा उपस्थिता इत्यस्य भोग्यसाहित्यपरत्वेन भोग्यसाहित्यपरत्वेन भोगसाम्ये प्रमाणीकरण असंभवात् इत्याशंक्य भोगसाम्य रूप सायुज्य प्रतिपादक श्रुतिवाक्यानि उदाहरति इत्यस्ति भावप्रकाशिकाया अत्र तु मुक्तस्य ब्रह्मसाम्य प्रतिपादनाच्च इत्यस्ति वस्तुतः अस्मिन् वाक्ये तदेव मया उक्तमस्ति पूर्वमपि अस्मिन् वाक्ये ब्रह्मसाम्य प्रतिपादनं तु नोच्यते ब्रह्मणा सह तद्गुणान् अनुभवति इत्येव उक्तमस्ति साम्यं तु न प्रतिपादितं वर्तते तदर्थं साम्यप्रतिपादकवाक्यं शुद्धप्रकाशिकायाम् अन्यद् उदाहृतम् इति मया पूर्वमेव उक्तम् तत् इतोपि विशदीकरोति भावप्रकाशिकाकारः इतोपि विशदीकरोति भावप्रकाशिकाकारः अत्र भोक्तृसाम्यं न प्रतिपाद्यते किल भोक्तृसाम्यं न प्रतिपाद्यते किल कथम् इदं वाक्यं प्रमाणं स्यात् इति प्रश्नं विधाय तत्र भोक्तृसाम्यप्रतिपादकं वाक्यान्तरं श्रुतप्रकाशिकायाम् उपात्तं वर्तते यदि परमपुरुषायत्तं मुक्तैश्वर्यं तर्हि तस्य स्वतन्त्रत्वेन तत्संकल्पान् मुक्तस्य पुनरावृत्ति सम्भावना शङ्केत्यत्राह तत्र सम्भावना इति पाठः सम्भव इति पाठः वर्तते सम्भावना इति पाठः पुनरावृत्ति सम्भावना शङ्का कथम् यदि परमपुरुषायत्तं मुक्तैश्वर्यं यदि परमपुरुषायत्तमेव मुक्तैश्वर्यं तर्हि सः स्वतन्त्रः वर्तते स्वतन्त्रः नाम स्वतन्त्रत्वे इदमपि अपेक्षितम् स्वतन्त्रत्वकथने इदमपि अपेक्षितं तस्य कर्मबन्धः सर्वोऽपि गतः इतः परं तस्य कथं पुनरावृत्तिर्भवेत् इति प्रश्नः भवति तथापि स्वतन्त्रत्वात् सः स्वतन्त्रः यत्किमपि कर्तुं शक्नोति सः पुनः पातयति किल इति चेत् तत्र उच्यते अनावृत्तिशब्दात् अनावृत्तिशब्दात् इति यथा निखलहेयप्रत्यनेककल्याणैकतानः निखलहेयप्रत्यनेककल्याणैकतानः जगज्जन्मादिकारणं समस्तवस्तु विलक्षणः सर्वज्ञः सत्यसङ्कल्पः आश्रित वात्सल्यैक जलधिः परमकारुणिक निरस्त समाभ्यधिक सम्भावनः परब्रह्माभिधानः परमपुरुषोऽस्ति इति शब्दादवगम्यते तत्र शब्दः कीदृशं परमात्मानं प्रतिपादयति निखिलेयप्रत्यने कल्याणैकतानः उभयलिङ्गम् अनन्तरं जगज्जन्मादिकारणम् जगज्जन्माद्यस्य यतः इत्यत्र उक्तं तत् समस्तवस्तु विलक्षणः अधिकं तु भेदनिर्देशात् अदृश्यत्वादिगुणको धर्मोक्तैः इत्यादिषु उक्तः विषयः सर्वज्ञः सत्यसङ्कल्पः आश्रितवात्सल्यैकजलधिः आश्रितवात्सल्यैकजलधिः इति कस्मिन् अधिकरणे उक्तः विषयः आश्रितवात्सल्यैकरचनानुपत्यधिकरणे अनन्तरं लोकवत्लीलाकैवल्यम् इत्यादौ आश्रितवात्सल्येकजलधित्वम् उक्तम् परमकारणिकत्वञ्च उक्तम् निरस्तसमाभ्यधिकसम्भावनः इति निरस्तसमाभ्यधिकसम्भावनः इति इत्यनेन तत्र निस्समाभ्यधिकत्वम् उक्तमस्ति निरस्तसमाभ्यधिकसम्भावनः परब्रह्माभिधानः परमपुरुषोऽस्ति इति शब्दादवगम्यते तत्र परब्रह्माभिधानः परमपुरुषः अस्तीति शब्दादवगम्यते एवम् अहरहरनुष्ठीयमानवर्णाश्रमधर्मानुगृहीत तत्र निरस्तसमाभ्यधिकसम्भावना इति पराधिकरणविषयः
पराधिकरण विषयः परब्रह्माभिधानः इति देवतस्य अधिकरणस्य विषयः। तत्रापि शास्त्रेष्वपि परम ब्रह्मेत्युच्यते इति पूर्वपक्षे उक्तं कुत्रचित् पूर्वपक्षी उक्तवान् परमपुरुषः अस्ति इति शब्दाद् अवगम्यते एवं शब्दाद् यथा अवगतं तथैव अहरः अनुष्ठीयमान वर्णाश्रम धर्म प्रतिदिनं सः वर्णाश्रम धर्मान् अनुतिष्ठति तेन अनुगृहीतं तदुपासनं भगवदुपासनं यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततम स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः अनुगृहीत तदुपासनं तदुपासन रूपं तत्समाराधनं भगवत्प्रीणनं भगवद आराधनं तेन प्रीतः उपासीनान अनादिकाल प्रवृत्तानां तदुत्तर कर्म संचय रूप अविद्यां विनिवर्त्य उपासीनान उपासीनाः ये वर्तन्ते तान् अनादिकाल प्रवृत्त अनंत दुस्तर कर्म संचयः कर्म संचयः एव अविद्या ताम अविद्यां विनिवर्त्य स्वयाथात्म्यानुभव रूप अनवधिकाश्यानंदं प्रापय्य स्वयं प्रापयति स्वप्राप्ते साधनं हि स्वयमेव स्वप्राप्ते स्वयमेव साधनं प्रापय्य पुनर्नावर्तयति इत्यपि शब्दादेव अवगम्यते अनावृत्ति कथम ज्ञायते शब्दादेव अवगम्यते एतावत् भगवत स्वरूप भगवतः एतादृशं वैशिष्ट्यं भगवतः अन्यानि सर्वाण्यपि वैशिष्ट्यानि शास्त्रे उक्तानि इदमपि वैशिष्ट्यं शास्त्रे उक्तमस्ति पुनः नावर्तयति इति शब्दः कः इति चेत् सखल्वेवं वर्तयन् यावदायुषं ब्रह्मलोकम् अभिसंपद्यते न च पुनरावर्तते न च पुनरावर्तते इत्यादिकः एक एव न च पुनरावर्तते इति अस्ति इति मन्ये द्विवारमस्ति किल यतः इदमेव वाक्यं प्रमाणमिति न अन्यान्यपि वाक्यानि बहूनि सन्ति यतः मोक्षस्य नित्यत्वप्रतिपादिका श्रुतिः वर्तते किल सर्वापि श्रुतिः न च पुनरावर्तते न च पुनरावर्तते इत्यर्थे एव वर्तते मोक्षः नित्यश्चेत् पुनरावर्ति नास्ति इति किल अर्थः तथा च भगवता स्वयमेव उक्तं मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतम् दुःखालयम् अशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिम् परमाङ्गता आब्रह्म भवनाल्लोकाः पुनरावर्तिनोऽर्जुनाम् स्वामिनां पाठः आब्रह्म भवनाल्लोकः आब्रह्म भवनात् लोकाः पुनरावृत्तिनोर्जुन पुनरावृत्तिना अर्जुन ब्रह्म भवनात् ब्रह्म भवनम् अस्ति किल तत्पर्यन्तं ये ये जनाः सन्ति ब्रह्मशब्देन चतुर्मुखा उच्यते तावत्पर्यन्तं ये ये सन्ति ते सर्वेऽपि पुनरावर्तिनः मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते न च उच्छिन्न कर्मबन्धस्य असङ्कुचित ज्ञानस्य परब्रह्मानुभवैक स्वभावस्य अत्र प्रश्नः क्रियते अयम् प्रश्नः क्रियते सिद्धान्तिना अयम् उच्छिन्न कर्मबन्धः नहुषादि दृष्टान्तः अत्र न भवति नहुषादि दृष्टान्तेनैव अत्र पूर्वपक्षः स्थापितः नहुषः इति कश्चित् राजा सः महान् आसीत् तस्य इन्द्रपदे आशा आसीत् तत्र शतम् अश्वमेधयागाः कृताः इन्द्रो जातः तदानीम् इन्द्रो जातस्य तस्य गर्वो जातः इन्द्रश्चेत् इन्द्रम् एकम् इन्द्रपदम् इति सः अमत्वा तत्र शची वर्तते किल ताम् अपि तत्र किं भवतु प्रीतवान् तामपि इष्टवान् सर्वे बहु मनसि खिन्नः जातः तदन्तः सप्तऋषयः आसन् तान् आहूय मम शिबिकां वहन्तु इत्युक्तवान् तदानीं तत्र सप्तऋषिषु सप्तऋषयः न केवलम् अन्येपि ऋषयः ये महर्षयः तत्र अगस्त्यः अपि अन्तर्गतः अगस्त्यः आगतः सः ह्रस्वः आसीत् तस्य शिबिकावहनकाले तस्य किञ्चित् उच्चावचरूपेण शिबिका वहनम् अभवत् तस्मिन् समये
तथा कोप जाता शन शिपिका जाता सर्प सर्प इत्युक्तवान् तस्य ऋषेः कोपो जातः सर्पो भव इत्युक्तवान् अयं नहुषः तत्र इन्द्रत्वे सत्यपि अजगररूपेण भूमौ पतितः अनन्तरं शापनिवृत्त्यनन्तरं सः मुक्तः इति भवतु यद्यपि तस्य शतं वर्षाणि यावत् इन्द्रपदम् आसीत् तत्पदं गतं पापवशात् तद्वत् अस्य कदाचित् भवति वा इति न भवति उच्छिन्नकर्मबन्धस्य कर्मबन्धस्तु उच्छिन्नः ज्ञानं तावत् अत्यन्तं विकसितं वर्तते तस्य किं नास्ति परब्रह्मैक परब्रह्मानुभवैक स्वभावः अयम् परब्रह्मानुभवैक स्वभावः अयम् परब्रह्मानुभवैक स्वभावः अयम् तदेक प्रियः तस्य अत्यन्तं प्रियः तदेक प्रियः इत्यस्य कोऽर्थः तदेक प्रियः नाम तस्य अत्यन्तं प्रियः स एक एव प्रियः यस्य सः एक एव प्रियः यस्य विचारः तदेक प्रियः सः एक एव प्रियः यस्य सः ब्रह्मणः प्रीतिपात्रम् अयम् इत्येव यथा नास्ति परब्रह्मानुभवैकस्वभावस्य तदेक प्रियस्य नाम तदेक प्रियस्य नाम तस्य अयम् एकः प्रियः इत्यर्थो वा स एव अस्य प्रियः तदेक प्रियः इत्यस्ति किल जगदेकवीरः जगदेकवीरः इत्युच्यते तद्भिन्नः वीरः नास्ति परन्तु जगदेकवीरः इत्युक्ते बहुव्रीहिसमासः नास्ति जगति अयमेव वीरः इत्यर्थः अनन्तरं तदेकप्रियः इत्यस्य कोऽर्थः पूर्वं परब्रह्मैक अनुभवस्वभावः इत्यस्ति तदेकप्रियस्य परब्रह्मानुभवैकस्वभावस्य परब्रह्मानुभवः एव अस्ति स्वभावः अन्यस्वभावः नास्ति तदेकप्रियस्य नाम स एव अस्य प्रियः इत्यर्थः अनवधिकाश्यानन्दं ब्रह्म अनुभवतः अन्यापेक्षा तदर्थारम्भात्यसम्भवात् पुनरावृत्तिशङ्का तस्य तु अन्यापेक्षा वर्तते एव तदर्थम् आरम्भः भवति वा तदर्थम् इच्छा भवति वा पुनरावृत्तिशङ्का न भवति तत्र बहूनि विशेषणानि दत्तानि कर्मबन्धस्तु गतः ज्ञानं तु विकसितं जातं सर्वज्ञो जातः परब्रह्मानुभव एव तस्य स्वभावः वर्तते परब्रह्मैव अस्य प्रियं वर्तते अथवा तदेकप्रियस्य इत्यस्य एवं वर्तते तस्य अयम् एकः प्रियः परन्तु अन्याकाङ्क्षा अपेक्षा नास्ति इत्यत्र उपवादकत्वेन वक्तव्यं किल एवं तस्य अयम् एकः प्रियः इति भवति अस्य सः प्रियः नास्ति चेत् आगन्तुं शक्यते एव तस्य परब्रह्मणि अस्य प्रीतिः नास्ति चेत् पुनः आगमिष्यति अत्र परब्रह्मानुभविकस्वरूपस्वभावस्य यतः स भ्रमेव अनुभवति ब्रह्मैव अनुभवति अत्र अन्यथा एवं स्वीकुर्मः तत्र अस्य अयं प्रियः उभयथापि स्वीक्रियता अस्य अयम् एकः प्रियः तस्य अयम् एकः प्रियः स च न च परमपुरुषः सत्यसङ्कल्पः अत्यर्थप्रियं ज्ञानिनं लब्ध्वा कदाचित् आवर्तयिष्यति अत्यर्थप्रियं ज्ञानिनं लब्ध्वा अयं परमपुरुषः सत्यसङ्कल्पः अहं नावर्तयति प्रियो हि ज्ञानिनः अहम् अत्यर्थं ज्ञानिनः प्रियः स च मम प्रियः उदारा सर्व एते सर्वेऽपि चतुर्विधा भजन्ते माम् इति उक्ताः सर्वे भक्ता मम उदाराः ज्ञानी तु आत्मैव मे मतम् ज्ञानीत्वात्मैव मे मतम् इत्यत्र बहु व्याख्यानं वर्तते
ज्ञानी तो आत्मयमेव तो नाम सर्वेषाम अहम अंतर्यामी मम सह अंतर्यामी इति नार्थः अहम अत्यंत मम धारकः सः अहम ज्ञानिनैव धृतो भवामि मम तु पोषणं सैव करोति इत्यर्थः आस्थितस्थ हि युक्तात्मा मामेव अनुत्तमां गतिं मामेव अनुत्तमां गतिं सः आस्थितः युक्तात्मा नाम आत्मशब्दस्य मनः अर्थः मनः मय्याभिमानं मनः कृत्वा इत्यर्थः किल मयि मनः तेन स्थापितं वर्तते सः बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेव सर्वमिति स महात्मा सुदुर्लभः सुदुर्लभः इति कुतः उक्तं दुर्लभः सुदुर्लभः इति सः दुर्लभः सुदुर्लभः इति कुतः उक्तम् इति तत्रापि व्याख्यानं कुर्वन्ति तत्र अत्यन्तं दुर्लभः इत्येवार्थः सूत्राभ्यासः शास्त्रपरिसमाप्तिं द्योतयति इति सर्वं समञ्जसम् तत्र पाद अध्यायान्ते पदावृत्ति क्रियते अध्यायान्ते पदावृत्ति क्रियते वैशेष्यात् तद्वादस्तद्वादः इति शास्त्रान्ते तावत् सूत्रावृत्ति क्रियते अनावृत्तिशब्दात् अनावृत्तिशब्दादिति